जाएं और अपनी सारी अटेंशन को अपनी सांस के ऊपर फोकस करें। श्रीं ह्रीं श्रीं ह्रीं। हमें सबसे पहले एक सीधी लाइन खींचनी है अपने दोनों कानों के बीच में। उसके सेंटर पॉइंट पे हमारी सोल सीट है, जहां हमारे शरीर रूपी गाड़ी का जो ड्राइवर है, जो हमारा क्रिएटर है, वो वहां बैठता है। अपनी सांस को बिल्कुल सीधा नीचे नाभि के नीचे स्वाधिष्ठान तक जाने देंगे। और इस सांस के साथ श्रीम और ह्रीम बीज को हर शरीर के अंदर आती हुई श्वास के साथ श्रीम और हर शरीर के बाहर जाते हुए श्वास के साथ ह्रीम। श्रीम ह्रीम श्रीम ह्रीम श्रीम ह्रीम। अपने शरीर के सारे जॉइंट से, जहां पर हमारा जितना भी स्ट्रेस इकट्ठा हुआ है, उसको क्लीन करेंगे। उसको thank you कहेंगे, उन जॉइंट्स को एक्नॉलेज करेंगे। श्रीं ह्रीं श्रीं ह्रीं श्रीं ह्रीं। हमारे सारे जॉइंट से सारा स्ट्रेस चला गया है। फिर भी कोई अगर डिटैचमेंट नहीं हुई है, उसको इन्वोक करने के लिए अपनी नाभि के ऊपर अपने मणिपुर चक्र में वम बीज पे अपना ध्यान ले जाते हुए श्रीं व्रीं श्रीं श्रीं व्रीं श्रीं श्रीं व्रीं श्रीं ह्रीं व्रीं ह्रीं ह्रीं व्रीं ह्रीं ह्रीं व्रीं ह्रीं श्रीं ह्रीं व्रीं ह्रीं श्रीं श्रीं ह्रीं व्रीं ह्रीं श्रीं श्रीं ह्रीं व्रीं ह्रीं श्रीं। अहं ब्रह्म परं धाम ब्रह्माहं परं पदम्। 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 हमारी नाभि से हमारे प्राणों की उत्पत्ति होती है। इस स्थान पे अपने संपूर्ण ध्यान को केंद्रित करते हुए, ये द्वार हमारा सिर्फ एक बार खुलता है जब हमारा जन्म होता है। और ये द्वार हमारे पूरे शरीर का केंद्र है। इस केंद्र में दुर्गा माँ का आवाहन करेंगे। और उनसे प्रार्थना करेंगे कि हमारे शरीर में जो हमारा रचयिता है, जहाँ जो दोनों कानों के बीच में जो सेंटर पॉइंट हमने आइडेंटिफाई करा था, उस पॉइंट तक इस प्राण रूपी शक्ति को जोड़कर अपने संपूर्ण शरीर को शुद्ध करेंगे। श्रीं ह्रीं क्लीं हसौं गर्दूं श्रीं क्लीं लक्षौं श्रौं दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्रीं क्लीं लक्षौं श्रौं दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्रीं क्लीं लक्षौं श्रौं दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्रीं क्लीं लक्षौं श्रौं दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्रीं क्लीं लक्षौं श्रौं दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्रीं क्लीं लक्षौं श्रौं दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्रीं क्लीं लक्षौं श्रौं दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्रीं क्लीं लक्षौं श्रौं दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्रीं क्लीं लक्षौं श्रौं दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्रीं क्लीं लक्षौं श्रौं दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्रीं क्लीं लक्षौं श्रौं दुर्गाय स्वाहा। अब हम अपने ध्यान को थोड़ा और ऊपर उठाते हुए स्वाधिष्ठान चक्र में जो जल तत्व है, उस जल का जो रस है और हमारे जितने भी रस हमारी शुद्धता के लिए इम्पोर्टेंट है, उन सभी रस को जागृत करेंगे और जो इम्पोर्टेंट नहीं है उस समस्त रस को अपने से दूर करेंगे। श्रीं ह्रीं क्लीं हसौं गर्दूं श्रीं क्लीं लक्षौं श्रौं दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ क्षरौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ क्षरौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ क्षरौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ क्षरौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ क्षरौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ क्षरौ दुर्गाय स्वाहा। और ऊपर उठते हुए अपने अनाहत चक्र में, हमारा अनाहत चक्र हमारे ब्लड की क्रिएशन, हार्ट, लिवर, पैनक्रियाज, हमारे शरीर में रक्त की उत्पत्ति, उसका शुद्धिकरण और उसको पूरे शरीर का डिस्ट्रीब्यूशन, सारे अंगों का जागरण, ये सब काम हमारे अनाहत चक्र में होते हैं। हमारे शरीर की अग्नि हमारे तेज को जागृत करती है और इस तेज से हमारी कुंडलिनी शक्ति हमारे चक्रों के अंदर जो ओजस्विता है वो ऊपर की तरफ बढ़ती है। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ क्षरौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ क्षरौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ क्षरौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ क्षरौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ क्षरौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ क्षरौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ क्षरौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ क्षरौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ क्षरौ दुर्गाय स्वाहा। अब अपने अनाहत चक्र से ऊपर उठते हुए अपने विशुद्धि चक्र को, जहाँ पर हमारे सारे विचार भाषा में परिवर्तित होते हैं और उन भाषा में हमारी 16 मातृकाएं जागृत होती हैं, ये सब कुछ हमारे शरीर में जो हमारा गला है वहाँ पर ये सारे के सारे कार्य संपन्न होते हैं। इन समस्त कार्यों में हमारे विचार शुद्ध हो और हमारी भाषा शुद्ध हो, इसके लिए अपने विशुद्धि चक्र से प्रार्थना करेंगे। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्रीः क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्रीः क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्रीः क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्रीः क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्रीः क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्रीः क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। अब हम विशुद्धि चक्र से ऊपर उठते हुए अपने मूलाधार चक्र में आएंगे। हमारा मूलाधार चक्र हमारे देखने सोचने के तरीके को बड़ा करता है। हम एक साथ अपने शरीर, मन और आत्मा को जोड़ने का प्रयास कर पाते हैं। हमारे संपूर्ण शरीर के सॉलिड वेस्ट को बाहर करके इसको दिव्य ऊर्जा ये चक्र प्रदान करता है। इस विशेष कार्य के लिए इसको धन्यवाद देंगे, इसका आभार मानेंगे और प्रार्थना करेंगे कि हमारा मूलाधार चक्र शुद्ध होकर हमारे तीनों शरीर, कारण शरीर, सूक्ष्म शरीर और स्थूल शरीर को समन्वय दे सके। श्रीं ह्रीं क्लीं हसौं गर्दूं श्रीः क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्रीः क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्रीः क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्रीः क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्रीः क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्रीः क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्रीः क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्रीः क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्रीः क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। अब हम ऊपर उठते हुए सबसे पहले अपने आज्ञा चक्र को, जो समस्त चक्रों को, उनके कार्यों को जोड़ना और अलग-अलग करने की बुद्धि प्रदान करता है। इस विशेष कार्य के लिए हम कभी ये नहीं समझ पाते कि हमारे सारे शरीर का कोऑर्डिनेशन इसी चक्र से होता है और ये चक्र हमारे हैंड, बॉडी मूवमेंट, मन, धर्म अधर्म, बुद्धि, इन समस्त चीज़ों का जो कोऑर्डिनेशन है, हमारे सेल का सेल से जुड़ना, टिश्यू बनना, इस तरीके के जितने भी कार्य हैं, हमारे इंटर सिस्टम्स का एक साथ कार्य करना, ये सब कुछ इस आज्ञा चक्र से होता है। इस विशेष कार्य के लिए अपने आज्ञा चक्र को धन्यवाद देंगे और ये प्रार्थना करेंगे कि ये सूक्ष्म से सूक्ष्म स्थिति में भी हमारे सारे कोऑर्डिनेशंस को सपोर्ट करे, हमें निर्णय लेने की क्षमता प्रदान करे, हम अपने निर्णय पर चल पाएं। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ क्षरौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ क्षरौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ क्षरौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। अब हम पुनः वहाँ आ गए जहाँ से हमने अपनी जर्नी को शुरू करा था। हमारा लब्धिकाग्र चक्र जो काल रूपी है, हमारे संपूर्ण शरीर को, उसमें पंच तत्वों को, पांच इंद्रियों को, कर्मेंद्रियों को, ज्ञानेंद्रियों को, हमारे आत्मा को, इन सब को एक बुलबुले की तरीके से होल्ड करके रखता है। इसकी सीमित और असीमित शक्तियों से ही हमारी आयु बढ़ती और घटती है। इस विशेष कार्य के लिए इसको धन्यवाद करेंगे और इसको आभार मानेंगे। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। अब हम अपने ध्यान को अपने सहस्त्रार चक्र में लेकर जाएंगे। हमारा सहस्त्रार चक्र साक्षात परमेश्वर की ऊर्जा से जुड़ा हुआ रहता है और जो कुछ भी अशुद्धि हमारे मन वचन कर्म में होती है उसको ये स्वयं शुद्ध करके, उस चित्त को ध्यान करके जहाँ संपूर्ण सत्य विराजमान होता है उस संपूर्ण सत्य को हमारी आंखें ग्रहण करती हैं, कान ग्रहण करते हैं, नाक ग्रहण करती है, नाभि ग्रहण करती है। ये सारे कार्य शुद्ध से भी शुद्ध स्थिति को प्राप्त होते हैं। उस शुद्धतम स्थिति में रखने के लिए इस चक्र को धन्यवाद देंगे, इसका आभार मानेंगे। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौ श्रौ दुर्गाय स्वाहा। अब हम अपने सहस्त्रार चक्र जो बंद है उसमें अपनी ध्यान को लेकर जाएंगे। हमारा ध्यान इस चक्र में उन चीजों के ऊपर रहता है जो हमें सुख, दुख, विभाग और संस्कार, इन चार चीजों से जोड़ते हैं। इन चार चीजों के जोड़ने के कारण यह चक्र हमारे को जन्म लेते ही उन भाव के बारे में बताता है जो हमें पैदा होते ही अच्छे लगते हैं, बुरे लगते हैं। हमारे संपूर्ण शरीर में हमारा अगला जन्म, उसमें हमारी क्या चीजें पसंद की होंगी, क्या नापसंद होंगी, उन सबको भी यही चक्र जागृत करके हमारे अगले जन्म में हमारे साथ जाने वाला चक्र यही है। इसी को सिद्धिदात्री का भी स्थान कहा गया है। इसी स्थान के कारण हमें अपने पूर्व जन्मों की याद रहती है, पूर्व जन्मों के संबंध जागृत रहते हैं। इन सभी चीज़ों को ध्यान में रखते हुए हम सबसे पहले इस चक्र को धन्यवाद देंगे, इसका आभार मानेंगे और इसकी शुद्धि के लिए प्रार्थना करेंगे। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौं श्रौं दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौं श्रौं दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौं श्रौं दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौं श्रौं दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौं श्रौं दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौं श्रौं दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौं श्रौं दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौं श्रौं दुर्गाय स्वाहा। श्रीं ह्रीं क्लीं हसौं गर्दूं श्री क्लीं लक्षौं श्रौं दुर्गाय स्वाहा। श्री पुरुष श्री हिरण्यवर्णां हरणिं सुवर्ण रजत सजां श्री क्लीं सहस्त्र शीर्षा पुरुषा सहस्राक्ष सहस्रपाद क्लीं श्री चंद्रां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह श्री क्लीं स भूमि सर्वत स्मृत्वा तिष्ठ दशांगुलम श्रीं ताम श्री ताम आवह जातवेदो लक्ष्मी मनपगामिनीं श्री क्लीं पुरुष एवेद सर्वं यद्भूतं यच्च भाव्यं क्लीं श्री यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहं श्री क्लीं उतामृतत्वस्येशानो यदन्नेनातिरोहति क्लीं श्री अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्री क्लीं एतावानस्य महिमातो ज्यायायांश्च पुरुषः क्लीं श्री श्रियं देवी मुखुवे शिरमा देवी जुष्यतां श्री क्लीं पादौ अस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि। क्लीं क्लीं श्री काम सोस्मितां हिरण्य प्राकारामाद्रां ज्वलंतीं तृप्तां तर्पयन्तीं श्री। क्लीं त्रिपादुर्ध्वम् उदयत पुरुषः पादो अस्य हा भवत् पुनः। क्लीं श्री पद्मे स्थितां पद्मवर्णां तामि होप हुए श्रियं श्री। क्लीं ततो विश्वं व्यक्रामत् साशनानतने अभि। क्लीं श्री चंद्रां प्रभासां यशसा ज्वलंतीं श्रियं लोके देवजुष्टामुदारां श्री। क्लीं ततो विराड जायत विराजो अधिपुरुषः। क्लीं श्री तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे श्री। क्लीं स जातो अत्यरिच्यत पश्चाद भूमि मथो पुरः। क्लीं श्री आदित्यवर्णो तपसोधिजातो वनस्पतिस्तव वृक्षोत बिल्व श्री। क्लीं तस्माद्यज्ञात सर्वहुता संभृतं पृषदाज्यं। क्लीं श्री तस्य फलानि तपसा नुदन्तु माया अंतराय रायाश्च बाह्या अलक्ष्मी श्री। क्लीं पशुस्तांश्चक्रे वायव्या नारायण्या ग्राम्याश्च ये। क्लीं श्री उपैतु मां देवसखा कीर्तिश्च मणिना सह श्री। क्लीं तस्माज्जमाज्ञात सर्वहुता ऋचा सामानि जग्गिरे। क्लीं श्री प्रादुर्भूतो अस्मि राष्ट्रे अस्मिन् कीर्तिं वृद्धि ददातु मे श्री। क्लीं छंदांसि जग्गिरे तस्माद्यजुस्तस्माद् जायत। क्लीं श्री क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाश्याम्यहं श्री। क्लीं तस्मादश्वा अजायन्त ये के चोभया दता। क्लीं श्री अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात् श्री। क्लीं गावो ह जग्गिरे तस्मात् तस्मज् जाता अजावया। क्लीं श्री गंधद्वारां दुराधर्षां नित्यपुष्टां करीषिणीं श्री। क्लीं तं यज्ञ बहिर्षि प्रोदानं पुरुषं जातं मग्रता। क्लीं श्री ईश्वरी सर्वभूतानां तामिहोप हुए श्रियं श्री। क्लीं तेन देवा अयजंत साध्या ऋष्यश्च ये। क्लीं श्री मनसा काममाकूतिं वाचा सत्यमशीमहि श्री। क्लीं यत् पुरुषं व्यदधु कतिधा व्यकल्पयन्। क्लीं श्री पशूनां रूपमनस्य मयि श्री श्रयतां यशा श्री। क्लीं मुखं किमस्यासीत् किं बाहु किमरूपादा उच्चेत। क्लीं श्री कर्दमेन प्रजा भूता मयि संभव कर्दम श्री। क्लीं ब्राह्मणो अस्य मुखमासीद बाहु राजन्य कृता। क्लीं श्री श्रियं वासय मे कुले मात्रं पद्मालिनीं श्री। क्लीं उरु तदस्य यद वैश्ये पदभ्या शूद्रो अजायत। क्लीं श्री आप सृजन्तु स्निग्धानि चिकलित वस्मे ग्रह श्री। क्लीं चंद्रमा मनसो जातश्चक्षो सूर्यो अजायत। क्लीं श्री नि च देवी मातरम श्रियं वासय मे कुले श्री। क्लीं श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत। क्लीं श्री आद्रां य कर्णीं यष्टिं सुवर्णां हेममालिनीं श्री। क्लीं यत् पुरुषेण हविषा देवा यज्ञमतन्वत। क्लीं श्री सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह श्री। क्लीं वसन्तो अस्यासीदाज्यं ग्रीष्म इद्म शरद्वी। क्लीं श्री ताम आवे आवह जातवेदो लक्ष्मीमन्पगामिनीं श्री। क्लीं सप्तस्यासन परिधयस्त्री सप्त समिधा कृता। क्लीं श्री यस्यां हिरण्यं प्रभूतं गावो दास्यो अश्विन विन्देयं पुरुषानहं श्री। क्लीं देवा यद्यज्ञं तन्वानाम् अबदनन् पुरुषं पशुं। क्लीं श्री या शुचि प्रयतो भूत्वा जूयादाज्य मन्वः श्री। क्लीं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन। क्लीं श्री श्रिया पंचदशर्चं च श्रीकामा सततं जपेत श्री। क्लीं ते हम नाकं महिमाना सचन्त यत्र पूर्वे साध्या सन्ति देवा। क्लीं ओम श्रीं श्रीं श्रीं। श्रीं ह्रीं क्लीं चामुण्डाय विच्चे। श्रीं ह्रीं। चामुण्डाय विच्चे। श्रीं ह्रीं क्लीं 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 चामुण्डाय विच्चे। श्रीं श्रीं श्रीं।